ॐ श्रीगुरुभ्यो नमः। श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। ॐ सोदितस्वातिरिक्तारिसूरिनन्दात्मभावितम् सूर्यनारायणाकारं नौमि चित्सूर्यवैभवम्। अस्य श्री आदित्यहृदयस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः, अनुष्टुप् छन्दः, आदित्यमण्डलान्तर्वर्ती परमात्मा देवता, सकलविघ्ननिवारणपूर्वक सर्वाभीष्टसिद्ध्यर्थे जपे विनियोगः। ॐ ततो युद्धपरिश्रान्तम् समरे चिन्तया स्थितम् रावणम् चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्याब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गुह्यम् सनातनम् येन सर्वानरेन् वत्स समरे विजयिष्यसि। आदित्यहृदयम् पुण्यम् सर्वशत्रुविनाशनम् जयावहम् जपेन्नित्यम् अक्षय्यम् परमम् शिवम्। सर्वमङ्गलमाङ्गल्यम् सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तम् समुद्यन्तम् देवासुरनमस्कृतम् पूजयस्व विवस्वन्तम् भास्करम् भुवनेश्वरम्। सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः। पितरो वसवः साध्या ह्यश्विनौ मरुतो मनुः वायुर्वह्निः प्रजा प्राणऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः स्वर्णरेता दिवाकरः। हरिदश्वः सहस्रार्चिः सप्त सप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्ताण्ड अंशुमान्। हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋग्यजुः सामपारगः घनवृष्टिरपाम् मित्रम् विन्ध्यवीथि प्लवङ्गमः। आतपी मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः। नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः। ज्योतिर्गणानाम् पतये दिनाधिपतये नमः। जयाय जयभद्राय हर्यश्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नम उग्राय वीराय सारङ्गाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषाम् पतये नमः। तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रवये लोकसाक्षिणे। नाशयत्येष वै भूतम् तदेव सृजति प्रभुः। आयत्येष तपत्येष वर्षत्येष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष एवाग्निहोत्रम् च फलम् चैवाग्निहोत्रिणाम्। वेदाश्च क्रतवश्चैव क्रतूनाम् फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः। एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव। पूजयस्वैनमेकाग्रो देवदेवम् जगत्पतिम्। एतत्त्रिगुणितम् जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणम् त्वम् वधिष्यसि। एवमुक्त्वा तदागस्त्यो जगाम च यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामास सुप्रीतो राघवः प्रयतात्मवान्। आदित्यम् प्रेक्ष्य जप्त्वा तु परम् हर्षमवाप्तवान्। त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणम् प्रेक्ष्य हृष्टात्मा युद्धाय समुपागतम्। सर्वयत्नेन महता वधे तस्य धृतोऽभवत्। अथ रविरवदन्निरीक्ष्य रामम् मुदितमनाः परमम् प्रहृष्यमाणः। निशिचरपति संशयम् विदित्वा सुरगणमध्यगतो वचस्त्वरेति। इति श्रीमद् रामायणे युद्धकाण्डे आदित्यहृदयम्। जपाकुसुमसङ्काशम् काश्यपेयम् महाद्युतिम् तमोरिं सर्वपापघ्नम् प्रणतोऽस्मि दिवाकरम्। दधिशङ्कतुषाराभम् क्षीरोदार्णवसम्भवम् नमामि शशिनं सोमम् शम्भोर्मकुटभूषणम्। धरणीगर्भसम्भूतम् विद्युत्काञ्चनसन्निभम् कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। प्रियङ्गुकलिकाश्यामम् रूपेण प्रतिमं बुधम् सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चनसन्निभम् बुद्धिभूतं त्रिलोकेशं तन्नमामि बृहस्पतिम्। हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलाचलनिवासं। नीलाञ्जनसमाभासम् रविपुत्रं यमाग्रजम् छायामार्ताण्डसम्भूतम् तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनम् सिंहिकागर्भसम्भूतम् तं राहुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशं तारकाग्रहमर्दनम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासमुखोद्गीतम् यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। नरनारी नृपाणां च भवेद्दुःस्वप्ननाशनम् ऐश्वर्यमतुलं देहस्यारोग्यपुष्टिवर्धनम्। ग्रहनक्षत्रजाः पीडाः तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमय्यान्ति व्यासो ब्रूते न संशयः। इति नवग्रहस्तोत्रम्। आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। ॐ अरुणाय नमः। ॐ शरण्याय नमः। ॐ करुणारससिन्धवे नमः। ॐ असमानबलाय नमः। ॐ आर्तरक्षणाय नमः। ॐ आदित्याय नमः। ॐ आदिभूताय नमः। ॐ अखिलागमवेदिने नमः। ॐ अच्युताय नमः। ॐ अखिलज्ञाय नमः। ॐ अनन्ताय नमः। ॐ इनाय नमः। ॐ विश्वरूपाय नमः। ॐ इज्याय नमः। ॐ इन्द्राय नमः। ॐ भानवे नमः। ॐ इन्दिरामन्दिराय नमः। ॐ वन्दनीयाय नमः। ॐ ईशाय नमः। ॐ सुप्रसन्नाय नमः। ॐ सुशीलाय नमः। ॐ सुवर्चसे नमः। ॐ वसुप्रदाय नमः। ॐ वसवे नमः। ॐ वासुदेवाय नमः। ॐ उज्ज्वलाय नमः। ॐ उग्ररूपाय नमः। ॐ ऊर्ध्वगाय नमः। ॐ विवस्वते नमः। ॐ उद्यत्किरणजालाय नमः। ॐ हृषीकेशाय नमः। ॐ ऊर्जस्वलाय नमः। ॐ वीर्याय नमः। ॐ निर्जराय नमः। ॐ जयाय नमः। ॐ ऊरुद्वयाभावरूपाय नमः। ॐ युक्तसारथये नमः। ॐ ऋषिवन्द्याय नमः। ॐ ऋग्भर्त्रे नमः। ॐ वृक्षचक्राय नमः। ॐ ऋजस्वभावचित्ताय नमः। ॐ नित्यस्तुत्याय नमः। ॐ ऋकारमात्रकावर्णरूपाय नमः। ॐ उज्ज्वलतेजसे नमः। ॐ वृक्षाधिनाथमित्राय नमः। ॐ पुष्कराक्षाय नमः। ॐ लुप्तदन्ताय नमः। ॐ शान्ताय नमः। ॐ कान्तिदाय नमः। ॐ घनाय नमः। ॐ कनत्कनकभूषाय नमः। ॐ खद्योताय नमः। ॐ लोनिताखिलदैत्याय नमः। ॐ सत्यानन्दस्वरूपिणे नमः। ॐ अपवर्गप्रदाय नमः। ॐ आर्तशरण्याय नमः। ॐ एकाकिने नमः। ॐ भगवते नमः। ॐ सृष्टिस्थित्यन्तकारिणे नमः। ॐ गुणात्मने नमः। ॐ घृणिभृते नमः। ॐ बृहते नमः। ॐ ब्रह्मणे नमः। ॐ ऐश्वर्यदाय नमः। ॐ शर्वाय नमः। ॐ हरिदश्वाय नमः। ॐ शौरये नमः। ॐ दशदिक्सम्प्रकाशाय नमः। ॐ भक्तवश्याय नमः। ॐ ओजस्कराय नमः। ॐ जयिने नमः। ॐ जगदानन्दहेतवे नमः। ॐ जन्ममृत्युजराव्याधिवर्जिताय नमः। ॐ औन्नत्यपदसञ्चारथसस्ताय नमः। ॐ असुरारये नमः। ॐ कमनीयकराय नमः। ॐ अब्जवल्लभाय नमः। ॐ अन्तर्बहिः प्रकाशाय नमः। ॐ अचिन्त्याय नमः। ॐ आत्मरूपिणे नमः। ॐ अच्युताय नमः। ॐ अमरेशाय नमः। ॐ परस्मै ज्योतिषे नमः। ॐ अहस्कराय नमः। ॐ रवये नमः। ॐ हरये नमः। ॐ परमात्मने नमः। ॐ तरुणाय नमः। ॐ वरेण्याय नमः। ॐ ग्रहाणां पतये नमः। ॐ भास्कराय नमः। ॐ आदिमध्यान्तरहिताय नमः। ॐ सौख्यप्रदाय नमः। ॐ सकलजगतां पतये नमः। ॐ सूर्याय नमः। ॐ कवये नमः। ॐ नारायणाय नमः। ॐ परेशाय नमः। ॐ तेजोरूपाय नमः। ॐ श्रीं हिरण्यगर्भाय नमः। ॐ ह्रीं सम्पत्कराय नमः। ॐ ऐं इष्टार्थदाय नमः। ॐ आशुप्रसन्नाय नमः। ॐ श्रीमते नमः। ॐ श्रेयसे नमः। ॐ भक्तकोटिसौख्यप्रदायिने नमः। ॐ निखिलागमवेद्याय नमः। ॐ नित्यानन्दाय नमः। ॐ श्रीसूर्यनारायणस्वामिने नमः। इति श्रीसूर्याष्टोत्तरशतनामावलिः। नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरिञ्चि नारायण शङ्करात्मने। हरिः ॐ। भुवनध्वान्तध्वंसायामिततेजसे हंसवाहनरूपाय भास्कराय नमो नमः। वेदाङ्गाय पतङ्गाय विहङ्गारूढमूर्तये हरिद्वर्णतुरङ्गाय भास्कराय नमो नमः। भुवनत्रयदीप्ताय भुक्तिमुक्तिप्रदाय च भक्तदारिद्र्यनाशाय भास्कराय नमो नमः। लोकालोकप्रकाशाय सर्वलोकैकचक्षुषे लोकोत्तरचरित्राय भास्कराय नमो नमः। सप्तलोकप्रकाशाय सप्तसप्तिरथाय च सप्तद्वीपप्रकाशाय भास्कराय नमो नमः। मार्ताण्डाय द्युमणये भानवे चित्रभानवे प्रभाकराय मित्राय भास्कराय नमो नमः। नमस्ते कमलानाथ नमस्ते कमलप्रिया नमः कमलहस्ताय भास्कराय नमो नमः। नमस्ते ब्रह्मरूपाय नमस्ते विष्णुरूपिणे नमस्ते रुद्ररूपाय भास्कराय नमो नमः। सत्यज्ञानस्वरूपाय सहस्रकिरणाय च गीर्वाणभीतिनाशाय भास्कराय नमो नमः। सर्वदुःखोपशान्ताय सर्वपापहराय च सर्वव्याधिविनाशाय भास्कराय नमो नमः। सहस्रपत्रनेत्राय सहस्राक्षस्तुताय च सहस्रनामधेयाय भास्कराय नमो नमः। नित्याय निरवद्याय निर्मलज्ञानमूर्तये निगमार्थप्रकाशाय भास्कराय नमो नमः। आदिमध्यान्तशून्याय वेदवेदान्तवेदिने नादबिन्दुस्वरूपाय भास्कराय नमो नमः। निर्मलज्ञानरूपाय रम्यतेजस्वरूपिणे ब्रह्मतेजस्वरूपाय भास्कराय नमो नमः। सत्यज्ञानाय सत्याय निर्मलज्ञानमूर्तये निगमार्थप्रकाशाय भास्कराय नमो नमः। कुष्ठव्याधिविनाशाय दुष्टव्याधिहराय च इष्टार्थदायिने तस्मै भास्कराय नमो नमः। भवरोगैकवैद्याय सर्वरोगापहारिणे एकनेत्रस्वरूपाय भास्कराय नमो नमः। दारिद्र्यदोषनाशाय घोरपापहराय च दुष्टशिक्षणधुर्याय भास्कराय नमो नमः। होमानुष्ठानरूपेण कालमृत्युहराय च दुष्टशिक्षणधुर्याय भास्कराय नमो नमः। सर्वसम्पत्प्रदात्रे च सर्वदुःखविनाशिने सर्वोपद्रविनाशाय भास्कराय नमो नमः। नमो धर्मनिदानाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षरूपाय भास्कराय नमो नमः। सर्वलोकैकपूर्णाय कालकर्मापहारिणे नमः पुण्यस्वरूपाय भास्कराय नमो नमः। द्वन्द्वव्याधिविनाशाय सर्वदुःखविनाशिने नमस्तापत्रयघ्नाय भास्कराय नमो नमः। कालरूपाय कल्याणमूर्तये कारणाय च विद्यायै भयसंहर्त्रे भास्कराय नमो नमः। इति पौराणिकसूर्यस्तोत्रम्। उदुत्यमिति सूक्तस्य प्रस्कण्वः काण्वर्षिः सूर्यो देवता गायत्री छन्दः अन्ते चतुर्णाम् अनुष्टुप् छन्दः जपे विनियोगः। ॐ उदुत्यम् जातवेदसम् देवम् वाहन्ति केतवाः दृशे विश्वाय सूर्यम् अपत्येतायवो यथा नक्षत्रायन्त्यक्तुभिः सूराय विश्वचक्षसे अदृश्रमस्य केतवो विरश्मयो जनान् भ्राजन्तो अग्नयो यथा तरणिर्विश्वदर्शतो ज्योतिष्कृदासि सूर्या विश्वमाभासि रोचनम् प्रत्यङ् देवानां विशः प्रत्यङ्मुदेशि मानुषान् प्रत्यङ् विश्वं स्वर्दृशे येनापावकचक्षासाभुरण्यन्तञ्जनाङ् त्वं वारुण पश्यासि विद्यामे शिरजस्पृत्वहामिमानो अक्तुभिः पश्यन् जन्मानि सूर्य सप्तत्वा हरितो रथे वहन्ति देव सूर्य शोचिष्केशं विचक्षण अयुक्त सप्तशुन्धुवः सूरो रथस्य नप्त्याः ताभिर्याति स्वयुक्तिभिः। उद्वयम् तमासस्परिज्योतिष्पश्यन्त उत्तारम्। देवम् देवत्रा सूर्यमगन्मज्योतिरुत्तमम्। उद्यन्नद्यमित्रमः आरोहन्नुत्ताराम् दिवम्। हृद्रोगम् ममासूर्यहरिमाणम् च नाशया। शुकेषु मे हरिमाणम् रोपणाकासु दध्मसि। अथो हारिद्रवेषु मे हरिमाणम् निदध्मसि। उदागादयमादित्यो विश्वेन सहसा सह। द्विषन्तम् मह्यम् रन्धयन्मो अहम् द्वेषते राधम्। चित्रम् देवानामित्यस्य सूक्तस्य कुत्स आङ्गीरस ऋषिः सूर्यो देवता त्रिष्टुप्छन्दः जपे विनियोगः। ॐ चित्रम् देवानामुदागादनेकम् चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षम् सूर्या आत्मा जगातस्तस्थुषश्च। सूर्यो देवीमुषसंरोचामानाम् मर्यो न योषामभ्येति पश्चात्। यत्रा नरो देवयन्तो युगानि वितन्वते प्रति भद्राया भद्रम्। भद्रा अश्वा हरितः सूर्यस्य चित्रायेतग्वा अनुमाद्यासः। नमस्यन्तो दिव आपृष्ठमस्तुः परिद्या वा पृथिवीयन्ति सद्यः। तत्सूर्यस्य देवत्वम् तन्माहित्वम् मध्याकर्तोर्वितातम् सञ्जाभारा। यदेदयुक्तहरितः सधस्तादाद्रात्रे वासस्तनुते सिमस्मै। तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपम् कृणुते द्योरुपस्थे। अनन्तमन्यदृशादस्य पाजः कृष्णमन्यद्धरितः सम्भारन्ते। अद्यादेवावुदिता सूर्यस्य निरंहासः पिप्रता निरावद्यात्। तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उदद्यो। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। विघ्नेशविधिमार्तण्ड चन्द्रेन्द्रोपेन्द्रवन्दिता नमो गणपते तुभ्यं ब्रह्मणां ब्रह्मणस्पते। शरदिन्दुविकासिमन्दहासां स्फुरदिन्देवरलोचनाभिरामाम् अरविन्दसमानसुन्दरास्याम् अरविन्दासनसुन्दरीं स्मरामि। अस्य श्रीसुदर्शनसहस्रनामस्तोत्रमालामन्त्रस्य अहिर्बुद्ध्यर्षिः अनुष्टुप्छन्दः श्रीसुदर्शनः परमात्मा देवता ह्रां बीजम् ह्रीं शक्तिः श्रीं कीलकम्। समस्ताभीष्टसिद्ध्यर्थं जपे विनियोगः। शङ्खम् चक्रम् च चापम् परशुमसिमिषुम् शूलपाशाङ्कुशाग्नेन बिभ्राणम् वज्रखेटौ हलमुसलगदाम् कुन्तमत्युग्रदंष्ट्रम् ज्वालाकेशम् त्रिनेत्रम् ज्वलदनलनिभम् हारकेयूरभूषम् ध्यायेत् षट्कोणसंस्थम् सकलरिपुजनप्राणसंहारचक्रम्। ॐ श्रीचक्रश्रीकरश्रीशः श्रीविष्णुः श्रीविभावनः श्रीमदान्धहर श्रीमान् श्रीवत्सकृतलक्षणः श्रीनिधिः श्रीवरस्रग्वे श्रीलक्ष्मीकरपूजितः श्रीरथः श्रीविभुः सिन्धुकन्यापतिरथोक्षजः अच्युतश्चाम्बुजग्रेवः सहस्रारः सनातनः समर्चितो वेदमूर्तिः समतीतः सुराग्रजः षट्कोणमध्यगो वीरः सर्वगोष्ठभुजः प्रभुः चण्डवेगो भीमरवः शिपिविष्टार्चितो हरिः शाश्वतः सकलः श्यामः श्यामलस्य कटार्दनः दैत्यारिः शारदस्कन्दः शकटाक्षनिरीक्षकः शरभारिर्भक्तवश्यः शशाङ्को वामनो व्ययः वरोथिवारिजः कञ्जलोचनो वसुधाधिपः वरेण्यो बाहुरानन्तश्चक्रपाणिर्गदाग्रजः गभीरो गोलकाधीशो गदापाणिः सुलोचनः सहस्राक्षश्चतुर्बाहुः शङ्खचक्रगदाधरः भीषणो भीतिदो भद्रो भीमोऽभीष्टफलप्रदः भीमार्जितो भीमसेनो भानुवंशप्रकाशकः प्रह्लादवरदः फाललोचनो लोकपूजितः उत्तरामानदो मानी मानवाभीष्टसिद्धिदः भक्तपालः पापहारे फलदो दहनध्वजः हरेशः कनको धाता कामपालः पुरातनः अक्रूरः क्रूररूपे च क्रूरहारे कुशेशयः मन्दरो मानिनीकान्तो मधुहा माधवप्रियः सुप्रतप्तस्वर्णरूपे बाणासुरभुजान्तकृत् धराधरो दानवारिर्धनुजेन्द्रादिपूजितः भाग्यप्रदो महासत्त्वो विश्वात्मा विगतज्वरः सुराचार्यार्चितो वश्यो वासुदेवो वसुप्रदः वसुन्धरो वायुवाहो वराहो वरुणालयः प्रणतार्तिहरः श्रेष्ठः शरण्यः पापनाशनः पावको वारणाधीशो वैकुण्ठो वीतकल्मषः वज्रदंष्ट्रो वज्रनखो वायुरूपे निराश्रयः निरेहो निःस्पृहो नित्यो नीतिज्ञो नीतिभावनः निरूपो नारदनुतो नकुलाचलवासकृत् नित्यानन्दो बृहद्भानु बृहदेशः पुरातनः निधीनामधिपोऽनन्तो नरकार्णवतारकः अगाधो विरलो मर्त्यो ज्वालाकेशः खगार्चितः तरुणस्तरुकृद्रक्तः परमस्तिक्तसम्भवः चित्यः सत्त्वनिधिः शास्त्रश्चिदानन्दः शिवप्रियः शिंशुमारश्यतमुखः शातकुम्भनिभः प्रियः भोक्तारुणेशो बलवान् बालग्रहनिवारकः सर्वारिष्टप्रशमनो महाभयनिवारकः बन्धुः सुबन्धुः सुप्रीतः सन्तुष्टः सुरसन्नुतः बीजकेश्यो भगो भानुरमितार्चिरपाम्पतिः। सुयज्ञो ज्योतिषश्यान्तो विरूपाक्षः सुरेश्वरः। वह्निप्राकारसंवेतो रत्नगर्भः प्रभाकरः। सुशीलः सुभगः स्वच्छः सुमुखः सुखदः सुखी। महासुरशिरश्छेत्ता पाकशासनवन्दितः। शतमूर्तिः सहस्रारो हिरण्यज्योतिरव्ययः। मञ्जुलो मञ्जुलाकारश्चन्द्रसूर्याग्निलोचनः। प्रभञ्जनस्तीक्ष्णधारः प्रशान्तः शारदप्रियः। भक्ष्यप्रियो बलिहरो लावण्यो लक्षणप्रियः। विमलो दुर्लभः सौम्यः सुलभो भीमविक्रमः। जितमन्युर्जितारातिर्महाक्षो भृगुपूजितः। तत्त्वरूपस्तत्त्ववेदे सर्वतत्त्वप्रतिष्ठितः। भावज्ञो बन्धुजनको दीनबन्धुः पुराणवित्। शस्त्रेशो निर्मदो नेता नरो नानासुरप्रियः। नाभिचन्द्रो न तामित्रो न देशकरपूजितः। दमनः कालिकः कर्मी कान्तः कालार्दनः कविः। कमनीयाकृतिः कालः कमलासनसेवितः। कृपालुः कपिलः कामी कामितार्थप्रदायकः। धर्मसेतुर्धर्मपालो धर्मे धर्ममयः परः। धातानन्दमयो दिव्यो ब्रह्मरूपे प्रकाशकृत्। सर्वयज्ञमयो यज्ञो यज्ञभुग्यज्ञभावनः। ज्वालाजिह्वशिखामौलिः सुरकार्यप्रवर्तकः। कालाधारः सुरारिघ्नः कोपः कालरूपभृत्। वह्निध्वजो वह्निसखो मञ्जुलद्रुममूलगः। दक्षः दानकारी च नरो नारायणप्रियः। दैत्यदण्डधरो दान्तः शुभाङ्गः शुभदायकः। लोहिताक्षो महारौद्रो मायारूपधरः खगः। उन्नतो भानुजः साङ्गो महाचक्रः पराक्रमी। अनिशोऽग्निमयश्चाग्निरविसोमसमप्रियः। अग्निवानग्निरसनो युद्धसेवे रविप्रियः। आश्रिता गौघविध्वंसी नित्यानन्दप्रदायकः। असुरघ्नो महाबाहुर्भीमकर्मा शुभप्रदः। शशाङ्कप्रणवाधारः समस्ताश्रीविशापहः। अर्को वितर्को विमलो विलगो बादरायणः। खादिरग्नश्चक्रवालः षट्कोणान्तर्गतः शिखे। दृढधन्वा षोडशाक्षो दीर्घबाहुर्धरे मुखः। प्रसन्नो वामजनको निम्नो नीतिकरः शुचिः। नरभेदे सिंहरोपे पुराहेशः पुरन्दरः। रविस्तुतो योधपालो योधपारिः सतां गतिः। ऋषिकेशो द्वित्रिमूर्तिर्द्विरष्टायुधभृद्वरः। दिवाकरो निशानाथो दिक्पालार्चितविग्रहः। धन्वन्तरिः श्यामलारिर्भक्तशोकविनाशकः। रिपुप्राणहरो जेता शूरश्चातुर्यविग्रहः। विधाता सच्चिदानन्दः सर्वदुष्टनिवारकः। उल्को महोल्को रक्तोल्कः सहस्रोल्कः शतार्चिषः। बुद्धो बौद्धहरो बौद्धजनमोहो बुधाश्रयः। पूर्णबोधः पूर्णरूपः पूर्णकर्मा महाद्युतिः। पूर्णमन्त्रः पूर्णगात्रः पूर्णषाड्गुण्यविग्रहः। पूर्णनेमिः पूर्णनाभिः पूर्णाशयः पूर्णमानसः। पूर्णसारः पूर्णशक्तिरङ्गसेवे रणप्रियः। पूरिताशोरिष्टदातिः पूर्णाभः पूर्णभूषणः। पद्मगर्भः पारिजातः परामित्रः शराकृतिः। भूभृद्वपुः पुण्यमूर्तिर्भूभृताम् पतिराशुगः। भाग्योदयो भक्तवश्यो गिरिजावल्लभप्रियः। गर्विष्ठो गजमानी च गमनागमनप्रियः। ब्रह्मचारे बन्धुमाने सुप्रतीकः सुविक्रमः। शङ्कराभीष्टदो भव्यः साचव्यः सव्यलक्षणः। महाहंसः सुखकरो नाभागतनयार्चितः। कोटिसूर्यप्रभो दीप्तो विद्युत्कोटिसमप्रभः। वज्रकल्पो वज्रसारो वज्रनिर्घातनिस्वनः। गिरीशमान्यदो मान्यो नारायणकरालयः। अग्निरुद्धः परामर्षि उपेन्द्रः पूर्णविग्रहः। आयुधेशश्यतारिघ्नः शमनश्यतसैनिकः। सर्वासुरवधोद्युक्तः सूर्यदुर्मानभेदकः। राहुविप्लोषकारी च काशीनगरदाहकः। वीयोषांशुः परञ्ज्योतिः सम्पूर्णक्रतुभुक्प्रियः। मान्धातृवरदश्युद्धो हरसेव्यः शचीष्टदः। सहिष्णुः फलभुग्वीरो लोकभृल्लोकनायकः। दुर्वासमुनिदर्पघ्नो जयदो विजयप्रदः। सुराधेशः सुरारातिर्गोविन्दकरभूषणः। रथरूपे रथादेशः कालचक्रः कृपानिधिः। चक्ररूपधरो विष्णुस्थूलः सूक्ष्मः शिखिप्रभः। शरणागतसन्त्राता वेतालारिर्महाबलः। ज्ञानदो वाक्पतिर्मौनी महावेगो महामणिः। विद्युत्केशो विहारेशः पद्मयोनिश्चतुर्भुजः। कामात्मा कामदः कामी कालनेमि शिरोहरः। शुभः शुचिः सुनासीरः शुक्रामित्रः शुभाननः। वृषकायो वृषारातिर्वृषभेन्द्रसुपूजितः। विश्वन्धरो वीतिहोत्रो वीर्यो विश्वजनप्रियः। विश्वकृद्विश्वहा विश्वो हर्ता साहसकर्मकृत्। बाणबाहुहरो ज्योतिः परात्मा शोकनाशनः। विमलाधिपतिः पुण्यो ज्ञाता ज्ञेयः प्रकाशकः। म्लेच्छप्रहारे दुष्टघ्नः सूर्यमण्डलमध्यगः। दिगम्बरो वृषाधीशो विविधायुधरूपकः। सत्यवान् सत्यवागीशः सत्यधर्मपरायणः। रुद्रप्रीतिकरो रुद्रवरदो ऋग्विभेदकः। नारायणो नक्रभेदी गजेन्द्रपरिमोक्षकः। धर्मप्रियः षडाधारो वेदात्मगुणसागरः। गदामित्रः पृथुभुजा रसातलविभेदकः। तमो वैरे महातेजा महाराजो महातपाः। समस्तारिहरः शान्तः क्रूरो व्योमेश्वरेश्वरः। स्थविरः स्वर्णवर्णाभः शत्रुसैन्यविनाशकृत्। प्राज्ञो विश्वतनुत्राता श्रुतिस्मृतिमयाकृतिः। व्यक्ताव्यक्तस्वरूपोंशः कालचक्रः कृपानिधिः। महाद्युतिरमेयात्मा वज्रनेमिः प्रभानिधिः। महास्फुलिङ्गधारार्तिर्महायुद्धकृतच्युतः। कृतज्ञः सहनो वाग्मी ज्वालामाला विभूषणः। चतुर्मुखसुतः श्रीमान् भ्राजिष्णुर्भक्तवत्सलः। चातुर्यगमनश्चक्रे चतुर्वर्गप्रदायकः। विचित्रमाल्याभरणस्तीक्ष्णधारः सुरार्चितः। युगकृद्युगपालश्च युगसङ्घो युगान्तकः। सुतीक्ष्णारगणो गम्यो बलिध्वंसस्त्रिलोकपः। त्रिनेत्रस्त्रिजगद्वन्द्यस्त्रिणीकृतमहासुरः। त्रिकालज्ञस्त्रिलोकज्ञस्त्रिनाभिस्त्रिजगत्प्रभुः। सर्वयन्त्रमयो मन्त्रः सर्वशत्रुनिबर्हणः। सर्वगः सर्ववित्सौम्यः सर्वलोकहितङ्करः। आदिमूलः सद्गुणाढ्यो वरेण्यस्त्रिगुणात्मकः। ध्यानगम्यः कल्मषघ्नः कलिगर्वप्रभेदकः। कमनीयतनुत्राणः कुण्डले मण्डिताननः। सुकुण्ठे कृतचण्डेशः सुसन्त्रस्तषडाननः। विषादे कृतविघ्नेशो विगतानन्दनन्दितः। मथितप्रमथव्योः प्रणतप्रमथाधिपः। प्राणभिक्षाप्रदोऽनन्तो लोकसाक्षी महास्वनः। मेधावी शाश्वतः क्रोरः क्रोरकर्मा पराजितः। हरिदुष्टोऽप्रमेयात्मा सुन्दरः शत्रुतापनः। योगयोगेश्वराधीशो भक्ताभीष्टप्रपूरकः। सर्वकामप्रदोचिन्त्यः शुभाङ्गः कुलवर्धनः। निर्विकारोऽनन्तरूपो नरनारायणप्रियः। मन्त्रयन्त्रस्वरूपात्मा परमन्त्रप्रभेदकः। भूतवेतालविध्वंसे चण्डकूष्माण्डखण्डनः। यक्षरक्षो गणध्वंसे महाकृत्याप्रदाहकः। शकले कृतमारीचो भैरवग्रहभेदकः। चूर्णे कृतमहाभूतः कबले कृतदुर्ग्रहः। सुदुर्ग्रहो जृम्भभेदे सूचे मुखनिषोदनः। वृकोदरबलोद्धर्ता पुरन्दरबलानुगः। अप्रमेयबलस्वामी भक्तप्रीतिविवर्धकः। महाभूतेश्वरः शूरो नित्यः शारदविग्रहः। धर्माध्यक्षो विधर्मज्ञः सुधर्मस्थापकः शिवः। विधूमज्ज्वलनो भानुर्भानुमान् भास्वताम्पतिः। जगन्मोहनपाटेरः सर्वोपद्रवशोधकः। कुलिशाभरणो ज्वालावृतः सौभाग्यवर्धनः। ग्रहप्रध्वंसकः स्वात्मरक्षको धारणात्मकः। सन्तापनो वज्रसारः सुमेधामृतसागरः। सन्तानपञ्जरो बाणताटङ्को वज्रकीलकः। मेखलाग्निशिखो वज्रपञ्जरः ससुराङ्कुशः। सर्वरोगप्रशमनो गान्धर्वविशिखाकृतिः। प्रमोहमण्डलो भूतग्रहशृङ्खलकर्मकृत्। कलावृतो महाशङ्कुदारणः शल्यचन्द्रिकः। चेतनोत्तारकः शल्यक्षुद्रोन्मूलनतत्परः। बन्धनावरणः शल्यकृन्तनो वज्रकीलकः। प्रत्येकबन्धनो ज्वालामण्डलः शस्त्रधारणः। इन्द्राक्षे मालिककृत्या दण्डश्चित्तप्रभेदकः। ग्रहवागुरिका सर्वबन्धनो वज्रभेदकः। लघुसन्तानसङ्कल्पो बद्धग्रहविमोचनः। मौलिकाञ्जनसन्धाता विपक्षमतभेदकः। दिग्बन्धनकरः सूचे मुखाग्निश्चित्तबन्धकः। जोराग्निमण्डलाकारः परकङ्कालमर्दनः। तान्त्रिकः शत्रुवंशघ्नो नानानिगलमोचनः। समस्तलोकसारङ्गे सुमहाविषदूषणः। सुमहामेरुकोदण्डः सर्ववश्याकरेश्वरः। निखिलाकर्षणपटुः सर्वसंमोहकर्मकृत्। संस्तम्भनकरः सर्वभूतोच्चाटनतत्परः। अहितामयकारे च द्विषन्मारणकारकः। एकायनगदामित्रविद्वेषणपरायणः। सर्वार्थसिद्धिदो दाता विधाता विश्वपालकः। विरूपाक्षो महावक्षा वरिष्ठो माधवप्रियः। अमित्रकर्शनः शान्तः प्रशान्तः प्रणतार्तिः। रमणीयो रणोत्साहो रक्ताक्षो रणपण्डितः। रणान्तकृद्रथाधारो रथाङ्गो रविपूरितः। सेरः विविधाकारो वरुणाराधितो वशी। सर्वशत्रुवधाकाङ्क्षी शक्तिमान् भक्तमानदः। सर्वलोकधरः पुण्यः पुरुषः पुरुषोत्तमः। पुराणः पुण्डरीकाक्षः परमर्मप्रभेदकः। वीरासनगतो वर्मा सर्वाधारो निरङ्कुशः। जगद्रक्षो जगन्मूर्तिर्जगदानन्दवर्धनः। उद्वेति सुभग इत्यस्य सूक्तस्य मैत्रावरुणिर्वसिष्ठ ऋषिः सूर्यो देवता त्रिष्टुप् छन्दः जपे विनियोगः। ॐ उद्वेति सुभगो विश्वचक्षाः साधारणः सूर्यो मानुषाणाम् चक्षुर्मित्रस्य वरुणस्य देवश्चर्मे वयः समविव्यक्तमांसि। उद्वेति प्रसवेता जनानाम् महान् केतुर्णवः सूर्यस्य समानम् चक्रम् पर्याविवृत्सन्नयेतशो वहाति धूर्षु युक्तः। विभ्राजमान उषसामुपस्थाद्रेभैरुदेत्यनुमद्यमानः। एष मे देवः साविता चच्छन्दयः समानम् न प्रामिनाति धामा। दिवो रुक्म ऊरुचक्षा उदेति दूरे अर्थस्तरणिर्भ्राजमानः। नूनम् जनाः सूर्येण प्रसूता अयन्नर्थानि कृणवन्नपांसि। उदुत्यदित्यस्य सूक्तस्य मैत्रावरुणिर्वसिष्ठ ऋषिः सूर्यो देवता प्रगाथश्छन्दः अन्त्यापुरवुष्णिक् जपे विनियोगः। ॐ उदुत्यद्दर्शतं वपुर्दिव एति प्रतिह्वरे यदे माशुर्वहाति देव एताशो विश्वस्मै चक्षासे अरम्। शीर्ष्णः शीर्ष्णो जगातस्तस्थुषस्पतिम् समया विश्वमारजाः। सप्तस्वसारः सुविताय सूर्यं वहन्ति हरितो रथे। तच्चक्षुर्देवहितं शुक्रमुच्चरात्। पश्येम शरदः शतं जीवेम शरदः शतम्। ॐ शान्तिः शान्तिः शान्तिः। नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्यायुगधारिणे नमः। यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपम् दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं देवगणैः सुपूजितं विप्रैस्तुतं भावनमुक्तिकोविदम्। तम् देवदेवम् प्रणमामि सूर्यम् पुनातु माम् तत्सवितुर्वरेण्यम्। यन्मण्डलम् ज्ञानघनम् त्वगम्यम् त्रैलोक्यपूज्यम् त्रिगुणात्मरूपम् समस्ततेजोमयदिव्यरूपम् पुनातु माम् तत्सवितुर्वरेण्यम्। यन्मण्डलम् गूढमतिप्रबोधम् धर्मस्य वृद्धिम् कुरुते जनानाम् यत्सर्वपापक्षयकारणम् च पुनातु माम् तत्सवितुर्वरेण्यम्। यन्मण्डलम् व्याधिविनाशदक्षम् यदृग्यजुस्सामसु सम्प्रगीतम् प्रकाशितं येन च भूर्भुवस्वः पुनातु माम् तत्सवितुर्वरेण्यम्। यन्मण्डलम् वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यद्योगिनो योगजुषाम् च सङ्घाः पुनातु माम् तत्सवितुर्वरेण्यम्। यन्मण्डलम् सर्वजनैश्च पूजितम् ज्योतिश्च कुर्यादिह मर्त्यलोके यत्कालकालाद्यमनादिरूपम् पुनातु माम् तत्सवितुर्वरेण्यम्। यन्मण्डलम् विष्णुचतुर्मुखाख्यम् यदक्षरम् पापहरम् जनानाम् यत्कालकल्पक्षयकारणम् च पुनातु माम् तत्सवितुर्वरेण्यम्। यन्मण्डलम् विश्वसृजम् प्रसिद्धम् उत्पत्तिदक्षप्रलयप्रगल्भम् यस्मिन् जगत्संहरतेऽखिलम् च पुनातु माम् तत्सवितुर्वरेण्यम्। यन्मण्डलम् सर्वगतस्य विष्णोः आत्मा परम् धाम विशुद्धतत्त्वम् सूक्ष्मान्तरैर्योगपथानुगम्यम् पुनातु माम् तत्सवितुर्वरेण्यम्। यन्मण्डलम् वेदविदोपगीतम् यद्योगिनां योगपथानुगम्यम् तत्सर्ववेद्यम् प्रणमामि सूर्यम् पुनातु माम् तत्सवितुर्वरेण्यम्। सूर्यमण्डलसुस्तोत्रम् यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। इति श्रीभविष्योत्तरपुराणे श्रीकृष्णार्जुनसंवादे सूर्यमण्डलस्तोत्रम्। भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टवागंसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। ॐ अथ सूर्याथर्वाङ्गिरसं व्याख्यास्यामः। ब्रह्मा ऋषिः गायत्री छन्दः आदित्यो देवता हंसः सोऽहमग्निनारायणयुक्तं बीजम् हृल्लेखा शक्तिः। वियदादिसर्गसंयुक्तम् केलकम्। चतुर्विधपुरुषार्थसिद्ध्यर्थे जपे विनियोगः। षट्स्वरारूढेन बीजेन षडङ्गम् रक्ताम्बुजसंस्थितम् सप्ताश्वरथिनम् हिरण्यवर्णम् चतुर्भुजम् पद्मद्वयाभयवरदहस्तम् कालचक्रप्रणेतारम् श्रीसूर्यनारायणम्। य एवं वेद स वै ब्राह्मणः। ॐ भूर्भुवः सुवः। तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सूर्य आत्मा जगतस्तस्थुषश्च सूर्याद्वै खल्विमानि भूतानि जायन्ते। सूर्याद्यज्ञः पर्जन्योऽन्नमात्मा। नमस्ते आदित्य, त्वमेव प्रत्यक्षं कर्म कर्तासि, त्वमेव प्रत्यक्षं ब्रह्मासि, त्वमेव प्रत्यक्षं विष्णुरसि, त्वमेव प्रत्यक्षं रुद्रोऽसि, त्वमेव प्रत्यक्षमृगसि, त्वमेव प्रत्यक्षं यजुरसि, त्वमेव प्रत्यक्षं सामासि, त्वमेव प्रत्यक्षमथर्वासि, त्वमेव सर्वं छन्दोऽसि। आदित्याद्वायुर्जायते, आदित्याद्भूमिर्जायते, आदित्यादापो जायन्ते, आदित्याज्ज्योतिर्जायते, आदित्याद्व्योमदिशो जायन्ते, आदित्याद्देवा जायन्ते, आदित्याद्वेदा जायन्ते। आदित्यो वा एष एतन्मण्डलम् तपति, असावादित्यो ब्रह्मा। आदित्योऽन्तःकरणमनोबुद्धिचित्ताहङ्काराः। आदित्यो वै व्यानः समानो दानोपानः प्राणः। आदित्यो वै श्रोत्रत्वक्चक्षोरसनघ्राणाः। आदित्यो वै वाक्पाणिपादपायोपस्थाः। आदित्यो वै शब्दस्पर्शरूपरसगन्धाः। आदित्यो वै वचनादानागमनविसर्गानन्दाः। आनन्दमयो विज्ञानमयो विज्ञानघन आदित्यः। नमो मित्राय भानवे मृत्योर्मा पाहि। भ्राजिष्णवे विश्वहेतवे नमः। सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु सूर्ये लयं प्राप्नुवन्ति यः सूर्यः सोऽहमेव च। चक्षुर्नो देवः सविता चक्षुर्न उत पर्वतः। चक्षुर्धाता दधातु नः। आदित्याय विद्महे सहस्रकिरणाय धीमहि तन्नः सूर्यः प्रचोदयात्। सविता पुरस्तात् सविता पश्चात्तात् सवितोत्तरात्तात् सविता धरात्तात् सविता नः सुवतु सर्वतातिगं सविता नो रासतां दीर्घमायुः। ओमित्येकाक्षरं ब्रह्मा घृणिरिति द्वे अक्षरे सूर्य इत्यक्षरद्वयम् आदित्य इति त्रीण्यक्षराणि। एतस्यैव सूर्यस्याष्टाक्षरो मनुः। यः सदा हरहर्जपति स वै ब्राह्मणो भवति। स वै ब्राह्मणो भवति। सूर्याभिमुखो जप्त्वा महाव्याधिभयात् प्रमुच्यते। अलक्ष्मीर्नश्यति। अभक्ष्यभक्षणात् पूतो भवति। अगम्यागमनात् पूतो भवति। पतितसम्भाषणात् पूतो भवति। असत्सम्भाषणात् पूतो भवति। मध्याह्ने सूर्याभिमुखः पठेत्। सद्योत्पन्नपञ्चमहापातकात् प्रमुच्यते। सैषा सावित्रीं विद्याम् न किञ्चिदपि न कस्मैचित् प्रशंसयेत्। य एतां महाभागः प्रातः पठति स भाग्यवान् जायते। पशून् विन्दति। वेदार्थं लभते। त्रिकालमेतज्जप्त्वा क्रतुशतफलमवाप्नोति। हस्तादित्ये जपति स महामृत्युन्तरति। स महामृत्युन्तरति। य एवं वेद इत्युपनिषत्। ॐ शान्तिः शान्तिः शान्तिः।